प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् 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 प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम्
त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासुतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम्
सौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् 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 त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् భవిష్యత్తులో మనం వచ్చేటువంటి వీడియోల కోసం మీరందరూ కూడా సబ్స్క్రైబ్ చేసుకుని ఈ ఛానల్ని వీక్షించి ప్రతి వీడియోకి కూడా మీరు కిందన మీ భావన తెలియజేసి మమ్మల్ని ప్రోత్సహిస్తే మేము భవిష్యత్తులో మరిన్ని వీడియోలు చేయడానికి మాకు మీ ద్వారా కొంచెం శక్తి అనేటువంటిది లభిస్తుంది. అమ్మవారి ఎంత ఇచ్చినా కూడా మీరందరూ కూడా ఇచ్చేటువంటి ప్రోత్సాహం కూడా మాకు చాలా ముఖ్యము. కనుక అందరూ కూడా మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మేము తలపెట్టినటువంటి తర్వాత కార్యక్రమాల్లో మీరు కూడా పాలు పంచుకొని అమ్మవారి యొక్క అనుగ్రహాన్ని మనం అందరూ పొందాలి అని చెప్పని ఆ అమ్మవారికి మనస్ఫూర్తిగా నమస్కారం చేసుకుంటాం. శ్రీమాత్రే నమః. శివాయ గురవే నమః.